वनस्पतयः शान्तिः विश्वे देवाः शान्तिः ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ तच्चक्षुर्देवहितं पुरस्ताच्चक्रमुच्चरत् पश्येम शरदशतं जीवेम शरदशतकं शृणुयाम शरदशतं प्रब्रवाम शरदशतम् अदीनास्याम शरदं शतं भूयश्च शरदशतात्। ॐ यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। ॐ येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदधेतान् प्रजया पशुभिर्ब्रह्मवर्चसे नान्नाद्येन समेधय स्वाहा इदमग्नये जातवेदसे इदं न ममाम्। ॐ अयन्तैध्मा आत्मा जातवेदस्ते नेद्धस्व बद्धस्व चेद्वर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसे नान्नाद्येन समेधय स्वाहा। ओम अयन्तैध्मा आत्मा जातवेदस्ते नेद्धस्व वर्धस्व चेद्वर्धय चास्मान् ఇప్పుడు జల ప్రసేచన మంత్రాలండి. తూర్పున కూర్చున్న వాళ్ళు ఒకసారి దోసిటి నిండా నీళ్లు తీసుకుని కుడి నుంచి ఎడమకి మీ హోమగుండం పక్కన ధారగా వేయాలి. ఆజ్యంలో పడకుండా చూసుకోండమ్మా. प्रतिष्ठति ओम सदानं भवति सदाय पुरुषस्य आयुष्येवेन्द्रिये प्रतिष्ठति ओम सदानं भवति सदाय पुरुषस्य आयुष्येवेन्द्रिये प्रतिष्ठति ओम सदानं भवति सदाय पुरुषस्य आयुष्यें दासे भूत समस्त देव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभव ब्रह्मेन्द्र गंगाधरां त्रैलोक्य कुटुंबिनीं सरसिजां वंदे मुकुंद प्रियां सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। वराङ्कुशोपाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके देवी नारायणी नमोऽस्तुते नारायणी नमोऽस्तुते नारायणी